ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र द्विरुक्तप्रकरणस्य स्वाध्याये स्मः। अस्य प्रकरणस्य पञ्चमः पाठः गतपाठः अस्माकं क्रमे सम्पन्नः। पञ्चमे पाठे सर्वादौ तत्र अस्माभिः क्रियासमविहारे च इति वार्तिकस्थं यद् उदाहरणं प्रदत्तं लुनीः लुनीः इत्येवं लुनाति, तस्य उदाहरणस्य विशिष्टा काचित् व्यवस्था दृष्टा। नाम तत्र उदाहरणे यः इति शब्दः दृश्यते सः प्रकृते लुनिः लुनिः इति यः वदन्नस्ति, लुनिः लवनक्रिया च या वर्तते सा क्रिया येन क्रियमाणा वर्तते, तत्र तस्मिन् सन्दर्भे अभेदान्वये तात्पर्यं ग्राहयति। कः इति शब्दः। अयं विषयः विस्तरेण मूले अग्रे स्पष्टीभविष्यति इति व्याख्यात्रा तत्र इङ्गितं कृतं। मूले नाम लकारार्थप्रकरणे आहत्य अतिशयितम् एककर्तृकं लवनम् इति अर्थः लुनीः लुनीः इत्येवं लुनाति इत्यस्य तत्र वाक्यस्य सम्पद्यते। तदनन्तरं नित्यवीप्सयोः इति सिद्धे भृशार्थे द्वित्वार्थम् इदं सूत्रं भवति इति तत्र मूले एव अयं विषयः उक्तः अस्माभिः च स्पष्टीकृतः। ततः पौनःपुण्ये अपि लोटासः समुच्चित्य द्योतकां लब्धुं वा इति तत्र प्रयोजनान्तरम् अस्य सूत्रस्य प्रकारान्तरेण उक्तं। नाम प्रयोजनं प्रकारान्तरेण उक्तं। नाम लुनीः लुनिः इत्यत्र पौनःपुण्ये लोटः द्विर्वचनस्य च समुच्चयार्थम् इदं सूत्रं भवति इति पङ्क्तेः आशयः च अस्माभिः व्याख्यायां दृष्टः। ततः तत्र अग्रे वार्तिकम् अस्माभिः पठितं। कर्मव्यतिहारे सर्वनाम्नः द्वे वाच्ये समासवच्च बहुलम् इति। अस्मिन् वार्तिके विशेषाः अस्माभिः केचन पठिताः। तत्र कर्मव्यतिहारप्रसङ्गः यदि जायमानः भवति अथवा कर्मव्यतिहारार्थः क्वापि जायमानः भवति तदा सर्वनामशब्दः यदि कोऽपि वर्तते तर्हि तस्य द्वित्वं भवति, समासवद्भावोऽपि भवति। केवलसमासवद्भावः तत्र उक्तः वर्तते, बहुलं बहुलत्वेन भवति इति वार्तिककृता तत्र उक्तम्। ततः बहुलग्रहणात् अन्यपरयोर्न समासवत्, सर्वनामशब्दः यः अन्यः पर इति च यः वर्तते तयोः समासवद्भावो न भवति इति तत्र अस्माभिः दृष्टम्। इतरशब्दस्य तु नित्यं, नाम सर्वनामशब्दः यः इतर इति वर्तते तस्य तु नित्यतया भवति। किं द्वित्वम् इति एकं वार्तिकं पठित्वा पुनः अस्य एव वार्तिकस्य अन्यद् वार्तिकं सहायकं यद् भवति तद् अग्रे अस्माभिः पठितम्। असमासवद्भावे पूर्वपदस्थस्य सुपः सुर्वक्तव्यः। नाम असमासवद्भावः यदा अस्माभिः कृतः भवति तर्हि पूर्वपदं यद् भवति तत्र
तस्य यः अथवा तस्माद् विहितः अथवा तस्मिन् पदे यः सुप् भवति, नाम सप्तविभक्तिषु अपि यः कोऽपि सुप् अथवा या कापि विभक्तिः तत्र परतः यदा भवति, यस्याः कस्यापि विभक्तेः यत्किमपि वचनं सुवौजसमौढ्षस् इत्यादि, तस्य सुः इति आदेशः वक्तव्यः। एवञ्च एतद् वार्तिकद्वयं पठित्वा अस्माभिः अग्रे उदाहरणानि तत्र साधितानि। तत्र मूले अन्योन्यं विप्राः नमन्ति इति पठितम्। अन्यम् अन्यम् इत्यवस्थायां तत्र अन्यत् प्रथमम् अन्यं यद् वर्तते तत्र या विभक्तिः सु इति वर्तते तस्याः स्थाने सु एवं वस्तुतः अम् विभक्तिः भवति, सु इति न भवति, अम् विभक्तिः भवति। अतः द्वितीया विभक्तेः एकवचनमिदम्। अतः तस्याः स्थाने सु इति आदेशो जायते। अतः अन्योन्यं नाम तस्य ऋत्वम् उत्वं गुणादिकं च विधाय अन्योन्यम् इति रूपं तत्र वयं प्राप्नुमः। तदनन्तरम् अन्योन्यौ इति अग्रे रूपं साधितम् अस्माभिः। अन्योन्यान् अन्योन्येन कृतम् अन्योन्यस्मै दत्तम् इत्यादिषु क्रमशः अन्योन्यौ अन्योन्यान् अन्योन्येन अन्योन्यस्मै इत्यादीनि उदाहरणानि तत्र साधितानि। अत्र वार्तिकद्वयस्य अपि प्रयोगः अथवा अपेक्षा अस्माभिः एषु उदाहरणेषु दृष्टा। अर्थात् तद्वार्तिकद्वयानुगुणमेव एतदुदाहरणद्वयस्य तत्र रूपसिद्धिः शक्ता इति भावः। समीचीनं। ततः अनन्तरं माघस्य अपि तत्र एकः प्रयोगः दृष्टः। अन्योन्येषां पुष्करैः आमृशन्तः इति माघेन तथा उक्तम्। नाम केचन ये वदन्ति नाम एतादृशं द्वित्वम् अथवा पूर्वपदस्य सु इति प्रत्ययः अयं प्रथमाविभक्तेः एव विषयः भवति इति नास्ति। अन्योन्येषाम् इति कविभिरपि तत्र प्रथमाविभक्तिम् अतिरिच्य अन्यत्रापि एतादृशी व्यवस्था दर्शिता वर्तते अथवा प्रयोगः कृतः वर्तते। एवं परस्परं नाम परस्परमित्यादीनि रूपाणि अपि सिद्ध्यन्ति। तत्र विशेषः उक्तः अत्र कस्कादित्वात् विसर्गस्य सः नाम विसर्ग यः अत्र विसर्गः वर्तते तस्य सकारादेशः कस्कादिगणपठितत्वात् भवति। नाम अयं शब्दः कस्कादिगणे पठ्यते इति कृत्वा ततः इतरशब्दमादाय रूपाणि दृष्टानि। इतरेतरम् इतरेतरेण इत्यादि नाम इमानि अपि रूपाणि तत्र भवन्ति। तदनन्तरम् अस्माभिः वार्तिकं तत्र आरब्धम् अग्रिमं स्त्रीनपुंसकयोः उत्तरपदस्थायाः विभक्तेः आम् भावो वा वक्तव्यः। नाम आम् इति आदेशः विकल्पेन वक्तव्यः इति तत्र उक्तम्। एवं किल। अतः तत्र रूपाणि अपि क्रमशः अस्माभिः दृष्टानि। यद्यपि यानि दृष्टानि तेषु रूपेषु अस्माभिः पुनरपि चर्चा कर्तव्या वर्तते। मूले तत्र अन्योन्याम् अन्योन्यं परस्परां परस्परम् इतरेतरं वा इमे ब्राह्मण्यौ कुले वा भोजयतः। अत्र यानि रूपाणि साधितानि तानि स्त्रीलिङ्गे अपि भवन्ति नपुंसकलिङ्गे अपि भवन्ति। अन्योन्याम् इति यद् रूपं वर्तते तत् स्त्रीलिङ्गे अपि भवति नपुंसकलिङ्गे अपि भवति। एवमेव अन्योन्यम् इति स्त्रीलिङ्गे अपि भवति नपुंसकलिङ्गे अपि भवति। परस्पराम् इत्यादिषु अग्रे अपि तथैव अस्माभिः बोद्धव्यम्। एतस्मिन् विषये इतोपि विस्तरेण व्याख्याता अग्रे कथयिष्यति। सामान्येन एतेषाम् उदाहरणानां तत्र मूले यथा वाक्यम् उक्तं वर्तते तस्मिन् वाक्ये अन्वयव्यवस्थां कृत्वा उपस्थापनं
दृष्टम् अस्माभिः व्याख्यायां गतपाठस्य अन्ते। गतपाठस्य च अन्ते व्याख्यायाः पङ्क्तयः अस्माभिः इत्थं लक्षिताः। तत्र उक्तम् अन्योन्यं वा इमे ब्राह्मण्यं कुले वा भोजयतः परस्परं वा इमे ब्राह्मण्यं कुले वा भोजयतः इतरेतरं वा इमे ब्राह्मण्यं कुले वा भोजयतः इत्यन्वयः। नाम मूले प्रदत्तस्य उदाहरणवाक्यस्य पदेषु मिथः इत्थम् अन्वयः भवति इति भावः, नाम सम्बन्धो भवति इति भावः। समीचीनम्। इति एतावान् विषयः अस्माभिः गते पाठे पठितः। अयञ्च अस्माकं क्रमे तत्र पञ्चमः पाठः अस्य प्रकरणस्य सम्पन्नः। अधुना तावत् वैयाकरणसिद्धान्तकौमुद्याः द्विरुक्तप्रकरणस्य अस्य षष्ठः पाठः अस्माकं क्रमे तत्र भवति आरब्धः। तत्र उच्यते, अग्रे पश्यन्तु, व्याख्याकारं पश्यामः। तत्र अन्याम् इत्यस्य द्वित्वे दलद्वये टाबभावात् इति वक्ष्यमाणतया अग्रे एका कारिका पठिष्यते। दलद्वये टाबभावः क्लीबे चाद्विरहः स्वमोः समासे सोरलुक्चेति सिद्धं बाहुलकात्रयम्। एवं खलु? इति अग्रे वक्ष्यते। अपि च एतया एव पङ्क्त्या मया अधुना पञ्चमः पाठः इत्युक्तवान् न षष्ठः पाठः, अस्य प्रकरणस्य षष्ठः पाठः आरब्धः भवति। यद्यपि षष्ठः एव उक्तः मया, तथापि विस्मृतवान्। भवतु, षष्ठः पाठः एतया पङ्क्त्या अस्य प्रकरणस्य आरब्धो भवति। तत्र अन्याम् इत्यस्य द्वित्वे, अन्योन्याम् इत्यत्र उच्यमानं वर्तते। दलद्वये टाबभावः, दलद्वये नाम द्वित्वानन्तरं तत्र दलद्वयं लभ्यते खलु। दलद्वयं नाम भागद्वयं लभ्यते खलु। अन्याम् इति एकः भागः, अन्याम् इति अपरः भागः, अथवा तत्र अन्याम् इति एकं दलम्, अन्याम् इति च द्वितीयं दलं, नाम अन्याम् इति वारद्वयं कथयति। इति दलद्वये टाबभावः, नाम टाप् न भवति, टापः अभावः वक्तव्यः इति वक्ष्यमाणतया इति अग्रे वक्ष्यते एकस्यां कारिकायां। पुंवत्वात् टापो निवृत्तौ, नाम टाबभावः भवति। एवं खलु, टाप् यदि निवृत्तः तर्हि तस्य स्त्रीलिङ्गत्वम् अपि न तिष्ठति, वा न वा? यतः टापि सत्येव स्त्रीलिङ्गत्वं भवति खलु। अतः तस्य प्रातिपदिकं यद्भवति तत् तथा भवति यथा पुंसि विद्यमानं प्रातिपदिकं भवति। नाम पुंवत्वम् इव प्राप्नोति सः अन्य इति शब्दः। सम्यक् वक्ष्यमाणतया पुंवत्वात् टापो निवृत्तौ, टापः निवृत्तिः भवति। समासवत्वाभावात्, नाम समासवत्वं तु अत्र न भवति, यतोहि तत्र बहुलग्रहणसामर्थ्यात् अन्यपरयोः न समासवत्वम् इति पूर्वमुक्तं, मूले एव अस्माभिः पठितं। तत्सर्वं व्याख्यानबलात् भवति, लक्ष्यानुरोधेन च भवति, तदस्माभिः पठितं।
एवं खलु कथयति समासवत्वाभावात् सुपोः अलुकि नाम तत्र सुपौ यौ वर्तेते तयोः अलुक् भवति एवं खलु टापः निवृत्तिः चेत् सुपोऽपि निवृत्तिः इति तु नास्ति खलु एवं किल अन्याम् अन्याम् इति आसीत् तत्र टापः निवृत्तिः जाता नाम तदेव दलद्वये टापभावः इति अग्रे वक्ष्यमाणनियमानुसारं वक्ष्यमाणकारिकानुसारं तर्हि किम् अम् इति विभक्तिः तु तथैव स्थास्यति वा न वा कथयति समासवत्वाभावात् सुपोः अलुकि सुप् यः वर्तते तस्य अलुक् भवति का स्थितिः तर्हि अन्य अम् अर्थात् अन्यम् अन्यम् इत्येव लब्धं खलु पूर्वपदस्थविभक्तेः सुभावे अधुना अन्य अम् इत्यवस्थायाम् असमासवद्भावे पूर्वपदस्थस्य सुपः सुरो वक्तव्यः इति यद्वर्तते तेन तदेव कथयति पूर्वपदस्थविभक्तेः सुभावे नाम पूर्वपदस्थपदे या विभक्तिः वर्तते नाम पूर्वस्य यः अम् वर्तते तस्य स्थाने सुभावः भवति वा न वा अन्य सु अन्यम् कथयति सुभावे ऋत्वे तोरोरप्लुतादप्लुतित्युत्वे नाम अन्य उ अम् उत्वे कथयति आदुगुणः भवति अन्योन्य अम् एवं खलु अन्य उ अन्यो अन्य अम् नाम अन्य अम् इति द्वितीयः अन्य अम् अर्थात् आहत्य पुनः वदामि अन्यो अन्य अम् कथयति उत्तरपदस्थविभक्तेः नाम उत्तरपदं किं वर्तते अन्य अम् इति तस्य विभक्तिः का अम् अनेन आम् भावे अनेन केन अनेन वार्तिकेन केन वार्तिकेन यद् वार्तिकं पठ्यमानं वर्तते किं वार्तिकं स्त्रीनपुंसकयोरुत्तरपदस्थाया विभक्तिरां भावो वक्तव्यः एवं खलु अनेन आम् भावे अन्योन्याम् इति रूपं सिद्धं भवति एवं खलु अयं तु आम् भावः यः उक्तः वर्तते विभक्तेः आम् भावः सः विकल्पेन उक्तः वर्तते इत्यपि स्मर्तव्यम् अतः एतावता अस्माभिः वस्तुतः यत् प्रयोगः साधितः सः स्त्रियाम् अन्याम् इति यत् स्वीकृतमासीत् तत्सन्दर्भे इदं रूपं सम्पन्नं किम् अन्योन्याम् अग्रे पश्यन्तु आम् भावविरहे तु नाम यस्मिन् पक्षे आम् न भवति नाम उत्तरपदस्था या विभक्तिः तस्याः स्थाने आम् इति आदेशः यस्मिन् पक्षे न भवति तस्मिन् पक्षे कथयन्नस्ति आम् भावविरहे तु पुंवत्वात् टापो निवृत्तौ नाम पुंवत्वात् टापः निवृत्तिं कथयति एषः परन्तु तदेव पुंवत्वात् टापः निवृत्तिः वस्तुतः तदेव सर्वनाम्नो वृत्तिमात्रे पुंवद्भावः इति एतेन वक्तव्यं पूर्वस्य एव इदम् इति तु अत्र प्रबन्धक नाम तत् नियामकं न स्यात् कुतः यतोहि तत्र प्रकृतिसमासः नास्ति अन्य अपि च इतर इति शब्दद्वये विषये क्षन्तव्य अन्य अपि च पर अनयोः द्वयोः विषये शब्दयोः सन्दर्भे तत्र बहुलग्रहणसामर्थ्यात् समासवद्भावो न भवति इति पूर्वमुक्तं वर्तते एवं खलु अतः एव अत्र किमुच्यते आम् भावविरहे तु पुंवत्वात् तर्हि पुंवत्वम् अत्र एतेन केन इति न उक्तम् अतः सद्यः सर्वनाम्नः वृत्तिमात्रे पुंवद्भावः इति भवतु प्राक्तनपङ्क्तौ अपि तथैव भवतु एवं खलु वस्तुतः टापः निवृत्तिः यदि जायमाना वर्तते तर्हि पुंवद्भावप्रवेशः भवेत् वा परन्तु टापः निवृत्तिः अग्रे दलद्वये टापभावः इत्युक्तं खलु सः नाम तस्यां कारिकायाम् उक्ताः विषयाः सूत्रवार्तिकादिभिः विहिताः विषयाः ये वर्तन्ते तेषामेव सङ्कलनं तत्र वर्तते अस्तु तद्विषये अपि अग्रे द्रक्ष्यामः
अतः टापः निवृत्तिः नाम दरद्वये टापभावः नाम कुतः पुंवद्भावकारणात् इति चिन्तयामः। अस्तु पश्यामः, तथापि पश्यामः। सद्यः भवतु, पङ्क्तेः समन्वयनार्थं सद्यः भवतु। नाम आं विरहे तु पुंवद्भावात् टापः निवृत्तौ, नाम पुंवद्भावः यः वर्तते तस्य टापः निवृत्तिः भवति। नैव पुंवद्भावं कृत्वा प्रकृतिर्टापः निवृत्तिः भवति। यस्मिन् पक्षे आं नास्ति नाम उत्तरपदविभक्तेः आमादेशः यस्मिन् पक्षे न भवति इति भावः। सम्यक्। आं तर्हि तदेव इदानीं टापः निवृत्तौ सत्याम् तत्र अन्य अन्य इत्येव खलु स्थितिः लब्धा पुनरपि। कथयति निवृत्तौ पूर्वपदस्थ विभक्तेः सुभावे नाम पूर्वपदस्था विभक्तिः का तस्याः स्थाने सु इति आदेशः पुल्लिङ्गवदेव अन्योन्यम् इति रूपम् इति। ओ सत्यम्। अत्र आं न भवति खलु, अतः पुल्लिङ्गे उत्तरपदस्य या विभक्तिः वर्तते सा तथैव तिष्ठति। अर्थात् अन्यम् इति सर्वनामशब्दः वा स्यात् पुल्लिङ्गे, यथा पुल्लिङ्गे यद्भवति तस्य अन्ते तु द्वितीया विभक्तेः एकवचने अम् इत्येव किल श्रूयते मानव, अतः तत्रापि अन्योन्यम् इत्येव रूपं भवति। अतः एतेन किं ज्ञायते नाम स्त्रीलिङ्गे अपि अस्माभिः तत्र नाम स्त्रीलिङ्गे अन्योन्याम् इत्यपि रूपं प्रयोक्तुं शक्यते, अन्योन्यम् इत्यपि रूपं प्रयोक्तुं शक्यते। कुतः? यतोहि उत्तरविभक्तेः आं भावः अत्र यः विहितः वर्तते सोऽयम् आं भावः विकल्पेन विहितः वर्तते। अतः सम्यक्। अतः एव तत्र मूले अन्योन्याम् अन्योन्यं वा ब्राह्मण्यौ कुले वा भोजयतः, अर्थात् अन्योन्यं ब्राह्मण्यौ भोजयतः अन्योन्यां ब्राह्मण्यौ भोजयतः इति उभयथापि प्रयोगः स्त्रीलिङ्गे शक्यते। एवम् अन्योन्यां कुले भोजयतः अन्योन्यं कुले भोजयतः इत्येतस्यापि उभयथापि रूपं प्रकृते शक्यते। एवं किल। इत्यस्ति। तर्हि एतावता विवरणेन अस्माभिः ज्ञातं यत् स्त्रीलिङ्गे रूपद्वयं भवति। तस्य अर्थमपि कथयति पश्यन्तु अग्रे। उदाहृत्य पश्यति दर्शयति नाम मूले यथा अन्वयः कृतः वर्तते, मूले यथा उदाहरणं प्रदत्तं वर्तते तस्य उदाहरणस्य अन्वयमुखेन पुनः सरलीकृत्य पृथक् वाक्यं कृत्वा कथयति अग्रे। इयं ब्राह्मणी अन्यां ब्राह्मणीं भोजयति, नाम इयं काचित् ब्राह्मणी अन्यां काञ्चित् ब्राह्मणीं भोजयति। अन्या तु इमाम् इत्येवम्, अर्थात् अन्या तु इमां नाम इयं या अस्ति तां भोजयति। अद्य एका एतां भोजयन्ती वर्तते, श्वः सा एतां भोजयन्ती वर्तते। अन्या तु इमाम् इत्येवं विनिमयेन ब्राह्मण्यौ भोजयतः इत्यर्थः। नाम इति एवम् अर्थः एतेषाम् अस्य उदाहरणस्य प्रकृते सम्भवति, अथवा तस्य उदाहरणस्य अर्थः आहत्य एवं रीत्या अस्माभिः ज्ञातव्यः इति भावः। सम्यक्। इदानीं नपुंसकलिङ्गे कथयति इदं कुलं कर्तृ अन्यत् कुलं भोजयति। नपुंसकलिङ्गे अपि कः अर्थः अत्र सम्भवति तद् कथयन्नस्ति। इदं कुलं कर्तृ नाम कर्तृरूपम् इदं कुलं नाम एकं कुलं किञ्चन वर्तते, तत् कुलम् अन्यत् कुलं भोजयति, नाम अन्यत् किञ्चन कुलं तत्र वर्तते तत् कुलं भोजयति। अन्यत् कुलं कर्तृ इदं कुलम् इत्येवं विनिमयेन, अन्यत् कुलं यद् वर्तते तद् इदं कुलं भोजयति। एवं विनिमयेन कुले भोजयतः इत्यर्थः। नाम द्वे कुले स्तः, ते द्वे कुले मिथः इत्थं भोजयतः। सम्यक्। अग्रे कथयति
अत्र अन्यत् शब्दस्य नपुंसकलिङ्गस्य कः शब्दः भवति? अन्यः, अन्यत् इति भवति। एवं खलु? अद्लादेशः भवति खलु तस्य सुप्रत्ययस्य स्थाने। तर्हि वस्तुतः मूलतः तु अन्य इत्येव शब्दः वर्तते। अन्यत् इति तु निष्पन्नं भवति। कथयति? नपुंसकलिङ्गस्य द्वित्वे पूर्वपदस्थायाः विभक्तेः सुभावे, पूर्वपदस्था या विभक्तिः वर्तते, अन्यत् अन्यत् एवं खलु श्रूयते। सुस्थाने अद्लादेशः भवति, स च अस्माभिः अद्रतरादिभ्यः पञ्चभ्यः इत्यत्र पठितः एव अस्ति। एवं खलु? कथयति? द्वित्वे पूर्वपदस्थायाः विभक्तेः सुभावे, पूर्वपदस्था या विभक्तिः तस्याः सुभावे, उत्तरपदस्थविभक्तेः आम् भावे। एवं खलु? न उत्तरपदस्था विभक्तिः या वर्तते तस्याः स्थाने आम् भावे, नाम आम् आदेशे अन्योन्याम् इति रूपं पश्यन्तु। नपुंसकलिङ्गे अपि अन्योन्याम् इति रूपं भवति आमादेशविधानसामर्थ्यात्। कथयति? आम् भावविरहे, नाम यस्मिन् पक्षे आम् भावः न भवति, आम् इति आदेशः न भवति, आम् भावविरहे तु क्लीबे चादृविरहः स्वमोः, क्लीबे अदृविरहः, नाम अदृ इति न भवति। अदृलादेशः सुप्रत्ययस्य स्थाने अम् प्रत्ययस्य स्थाने च न भवति इति वक्ष्यमाणतया, नाम इति वक्ष्यते। क्व? कारिकाया। कारिका च अचिरेण अस्माभिः पठिष्यते। कथयति? इति वक्ष्यमाणतया पुंवत्वात् अदृडादेशाभावे, नाम अदृडादेशस्तु नपुंसकलिङ्गे एव वर्तते, पुंलिङ्गे तु न भवत्येव, वा न वा? पुंवत्वात् अदृडादेशाभावे, नाम अदृडादेशः अपि तत्र न प्रवर्तते। कथयति? अन्योन्यम् इति पुंवदेव रूपम् इति भावः। तर्हि पुंलिङ्गे यथा अन्योन्यम् इति साधितं, तद्वदेव रूपम् अत्रापि भवति इति भावः। तर्हि अन्योन्याम् अन्योन्यम् इति द्विविधमपि रूपम् अत्र सम्भवति। एवं खलु? ततः अग्रे कथयति? एवं स्त्रीत्वे पराम् इति पदस्य द्वित्वे, नाम इदानीं यदि स्त्रीलिङ्गे परशब्दः प्रयुक्तः, अत्रापि टाबन्तः स्त्रीलिङ्गे, तर्हि द्वित्वे, नाम द्वित्वे कृते दलद्वये अपि पुंवत्वात्, दलद्वये अपि पुंवत्वं भवति। टापः निवृत्तौ, नाम टाप् तत्र न तिष्ठति, तस्य निवृत्तौ सत्यां पूर्वोत्तरपदस्थविभक्त्योः, पूर्वपदे या विभक्तिः भवति, उत्तरपदे च या विभक्तिः भवति, क्रमेण सुभावे, क्रमेण तस्य स्थाने सु इति आदेशः भवति, आम् भावे च आम् इत्यपि आदेशः भवति, परस्पराम् इति रूपम्। सम्यक्? परस्पराम् इति भवति, स्त्रीलिङ्गे अपि भवति, नपुंसकलिङ्गे अपि भवति, यथा पूर्वम् अन्योन्यां तद्वत्। कथयति? आम् भावविरहे तु, नाम यस्मिन् पक्षे आम् भावः न भवति, द्वित्वे, नाम द्वित्वे कृते पुंवत्वात् टापः, नाम पुंवत्वं भवति, अतः टाप् तत्र भवति। अत्रापि सर्वनाम्नो वृत्तिमात्रपुंवद्भावो वक्तव्यः इति पुंवद्भावः स्यात् इति चिन्तयामि। कथयति? टापो निवृत्तौ, नाम टाप् तत्र न तिष्ठति, पूर्वपदस्थविभक्तेः, नाम पूर्वपदं यद् वर्तते तस्य विभक्तेः सुभावे, अर्थात् सु इति आदेशे सति परस्परम् इति रूपं भवति। परस्परम् इत्यस्य रूपस्य सिद्धिर्जायते इति भावः। अग्रे कथयति? नपुंसके तु परम् इत्यस्य द्वित्वे, नपुंसकलिङ्गे इदानीं चर्चां करोति, तत्र कथं का व्यवस्था। कथयति? परम् इत्यस्य द्वित्वे पूर्वपदस्थविभक्तेः सुभावे, नाम पूर्वपदस्था या विभक्तिः तस्याः सुभावे, तस्याः स्थाने सु इति आदेशः भवति, उत्तरपदस्थविभक्तेः आम् भावे परस्पराम् इति रूपं, नाम परस्पराम् इति रूपं सिद्ध्यति। एवं खलु? कथयति? आमभावे तु,
नाम यस्मिन् पक्षे अयम् आम् इति न भवति तस्मिन् पक्षे तु द्वित्वे नाम द्वित्वं भवति। पूर्वपदस्थविभक्तेः सुभावे नाम पूर्वपदस्य या विभक्तिः वर्तते तस्याः स्थाने सु इति आदेशे परस्परम् इति रूपं नाम परस्परम् इति रूपं सिद्धं भवति। एवं खलु। अग्रे इतरशब्दविषये कथयन्नस्ति। इतराम् इत्यस्य द्वित्वे तदेव इदानीं स्त्रीलिङ्गे अस्ति उच्यमानमिदं। पुंवत्वात् टापो निवृत्तौ नाम पुंवत्वे सति टापः अत्र निवृत्तिः भवति। उत्तरपदस्थभक्तेः आम् भावे नाम उत्तरपदं यद् वर्तते तत्र विद्यमाना या विभक्तिः तस्याः स्थाने आम् इति आदेशे सति एवं किल। समासवत्वात् अत्र तु समासवत्वं भवत्येव किल। पूर्वपदस्थविभक्तेः लुकि प्रकृते समासवद्भावः वर्तते अतः पूर्वपदस्थविभक्तिः या वर्तते तस्याः लुकि सति इतरेतराम् इति रूपं सिद्धं भवति। यतोहि पूर्वपदस्य विभक्तेः सुः इति तु असमासे एव उक्तः खलु। असमासवद्भावे पूर्वपदस्य सुपः सुर्वक्तव्यः इति। एवं खलु। कथयति आभ्यां नैव आम् भावविभक्तेराम् भावे किमुच्यते नैव किमुच्यते इतरेतराम् इति साधितं खलु। आम् भावविरहे तु नाम आम् भावः यस्मिन् पक्षे न भवति नाम उत्तरपदस्था या विभक्तिः वर्तते तस्याः आम् इति यस्मिन् पक्षे न भवति तदा तु इतरेतरम् इति रूपम्। एवं खलु। कथयति नपुंसकस्य तु इतरेतरच्छब्दस्य द्वित्वे पुंवत्वात् अदडादेशविरहे पूर्वपदस्थविभक्तेः लुकि नाम पूर्वपदस्था या विभक्तिः वर्तते तस्याः लुकि उत्तरपदस्थविभक्तेः आम् भाव तदभावाभ्यां रूपम्। एवं खलु। पुनः पश्यन्तु नपुंसकस्य तु नाम नपुंसके विद्यमानस्य तु कस्य इतर इति शब्दस्य इतरत् इति यथा भवति। कथयति इतरशब्दस्य द्वित्वं भवति इतरत् इतरत् इति भवति पुंवत्वात् अदडादेशविरहे नाम पुंवत्वं भवति अतः अदडादेशोऽपि न भवति सर्वनामवृत्तिमात्रे पुंवद्भावः वक्तव्यः इति। तर्हि पूर्वपदस्था या विभक्तिः तस्याः स्थाने नैव नाम अदडादेशः न भवति। यथा अदडादेशस्तु नपुंसकलिङ्गस्य विषयः खलु भवति। पुंवद्भावः अस्ति चेत् अदडादेशोऽपि न भवति। अदडादेशविरहे पूर्वपदस्थविभक्तेः लुकि नाम पूर्वपदस्था या विभक्तिः तस्याः लुक् भवति का सा अम् इत्येव खलु। प्रथमविभक्तेः एकवचने सु भवति द्वितीयविभक्तेः एकवचने अम् भवति। विभक्तेः लुकि उत्तरपदस्थविभक्तेः आम् भाव तदभावाभ्यां नाम उत्तरपदस्था विभक्तिः या वर्तते तस्याः विभक्तेः आम् भावः नाम आम् भावः यस्मिन् पक्षे भवति तदभावाभ्याम् आम् भावः च यस्मिन् पक्षे न भवति रूपद्वयं नाम रूपद्वयं तत्र भवति इति। एवं खलु। परन्तु अत्र नपुंसकलिङ्गपक्षे आम् भावः यस्मिन् पक्षे न भवति तस्मिन् पक्षे अपि इतरेतरम् इत्येव रूपं साधितं वर्तते। इतरेतरत् कुतः न पुंवद्भावः यः एतेन व्याख्यात्रा पुनः पुनः खलु उच्यमानः वर्तते तत्र मम कः संशयः नाम अस्तु यत्र समासः वर्तते तत्र पुंवद्भावः उक्तश्चेदपि तत्र पूर्वस्य एव इदं भस्त्रेषाजाज्ञा इति नियमनात् इति पूर्वमुक्तं वर्तते खलु। भस्त्रेषाजाज्ञा इति नियमवशात् पूर्वस्य एव इदं भवति।
वानवः। तर्हि उत्तरपदस्य तु तत्र पुंवद्भावः न स्यात्। पुंवद्भावः यदि न स्यात् तर्हि नपुंसकलिङ्गे एव तद्रूपं, नपुंसकलिङ्गे एव यदि तद्रूपं तर्हि तत्र उत्तरपदस्य तु समासत्वात्, नाम समासत्वे सत्यपि तत्र अद्दतरादिभ्यः पञ्चभ्यः इत्यनेन अद्लादेशः कुतो न स्यात्। एवं किल। अन्योन्यम् इमे कुले भोजयतः इति नपुंसकलिङ्गे यदि वयं चर्चां कुर्मः तर्हि अन्यशब्दात् सुप्रत्ययः विहितः भवति, तस्य अं च विहितः भवति। नाम अम् इति द्वितीयाविभक्तेः एकवचने। अद्लत्रादिभ्यः पञ्चभ्येतेन अद्लादेशः भवति। अतः प्रथमाविभक्तेः एकवचने, द्वितीयाविभक्तेः एकवचने अन्यत् एवं रीत्या रूपं भवति। मानव अन्यत् इति यत् पदं भवति तस्य तदेव कर्मव्यतिहारे सर्वनामोदयवाच्य समासवच्च बहुलम् इत्यनेन नित्यतया द्वित्वं भवति। अन्यत् अन्यत् इति लभ्यते। पूर्वपदे अन्यत् इति श्रूयते खलु, तत्र अं विभक्तिः, तस्य स्थाने एव खलु अद् इति आदेशः विहितः। अतः पूर्वपदस्य सुपः सुर् वक्तव्यः इति अस्तु अङ्गीकुर्मः। का स्थितिः जाता? अन्यस् अन्यत्, ऋत्वादिकं विधाय अन्योन्यत् इति भवति। इदानीं स्त्रीनपुंसकयोः उत्तरपदस्थायाः विभक्तेः आं भावो वा वक्तव्यः इति विकल्पेन आं भावः जातः। तर्हि अदृढ यः वर्तते, यः अम् इत्यस्य स्थाने आगतः वर्तते, तस्य स्थाने आम् इति भवति, अन्योन्याम् इति रूपं भवति। ओ सत्यम्। अग्रे तत्र अस्माभिः पठिष्यते दलद्वये टाबभावः क्लीबे च आदृढविरहः स्वमोः कथयति। आम् नाम तत्र नाम यस्मिन् पक्षे, नाम अस्माभिः क्व चिन्त्यमानमासीत्, यस्मिन् पक्षे आं न भवति तत्र तदेव अग्रे यद् तदेव वार्तिकम् अथवा कारिका एका पठिष्यते अचिरात्। दलद्वये टाबभावः क्लीबे चादलविरहः स्वमोः, नाम क्लीबे नपुंसकलिङ्गे च स्वमोः अदलादेशः न भवति इति। तत्र अदलादेशविरहकारणात् अन्योन्यम् इत्येव रूपं भवति, पुंवदेव रूपं भवति। अतः एषः व्याख्याता अत्र यत् पुनः पुनः कथयन् अस्ति खलु, पुंवत्वात् अदलादेशविरहे, पुंवत्वं कथं भोः? पुंवत्वं तु न सम्भवति। उत्तरपदस्यापि पुंवद्भावः सर्वनाम्नो वृत्तिमात्रे पुंवद्भावः इत्यनेनापि न सम्भवति। कर्मधारयोद्भावः अस्ति चेदपि पुंवत्कर्मधारये जातीयदेशीयेषु इत्युच्यते। तत्र पूर्वपदस्यैव खलु पुंवद्भावः भवति, किम् उत्तरपदस्यापि पुंवद्भावः भवति वा? तथा नास्ति खलु। अतः यत् अग्रे प्राचीनकारिका एका पठिष्यते, तत्र अदृढभावविरहः स्वमोः, नाम सु अपि च अम् इत्यनयोः नपुंसकलिङ्गे अदलादेशः न भवति इति अस्माभिः यत् पठिष्यते, तत्कारणात् नपुंसकलिङ्गे अन्योन्य इति उक्ते सति अन्योन्य अम् इत्यवस्थायाम् आमादेशः यस्मिन् पक्षे न भवति तस्मिन् पक्षे अयं यः अदृढ इति वर्तते तस्य अभावः, तस्य विरहः नाम सः न भवति। अतः अन्योन्य तत्र अम् इति तथैव तिष्ठति, तस्य स्थाने अदृढादेशः न भवति, द्वितीयाविभक्तेः एकवचने इति भावः। समीचीनम्। तच्च अस्माभिः अग्रे पठिष्यते इति पूर्वमुक्तमेव, मूले आगमिष्यति। कथयति अग्रे पश्यन्तु, इदानीं पङ्क्तिः अस्ति। आं तर्हि एतावता अस्माभिः किं नाम मूले यानि रूपाणि दत्तानि सन्ति, अन्योन्याम्, अन्योन्यं, ततश्च परस्परां, परस्परम्, इतरेतराम्, इतरेतरम् इति यत् पठितं, तत्र
रूपद्वयं यत् साधितं तत् प्रतिरूपद्वयं नपुंसकलिङ्गे अपि भवति स्त्रीलिङ्गे अपि भवति इति अस्माभिः तत्र विशेषः द्रष्टव्यः। पुल्लिङ्गे तु नास्ति विशेषः, तत्र तु अन्योन्यः इति प्रथम, अन्योन्यम् इति द्वितीय, तावदेव। अयम् आम्भावविकल्पस्तु स्त्रीलिङ्गे नपुंसकलिङ्गे इत्येवं लिङ्गद्वये एव अस्ति, अस्माभिः पठ्यमानः अथवा उच्यमानः ग्रन्थकारेण अथवा शास्त्रकृता। अधुना अग्रे आगच्छामः। तत्र उच्यते अत्र भाष्यादौ द्वितीयादिविभक्त्यन्तस्य उदाहरणात् इतरविभक्तिषु आम्भावो न भवति इति प्राचीनमतमाः अत्र केचिदिति। नाम केचन एवं कथयन्ति, नाम प्रकृते तु भोः द्वितीयादिविभक्त्यन्त उदाहरणात् इतरविभक्तिषु आम्भावः न भवत्येव। नाम भाष्ये यथा अत्र उदाहरणानि दृश्यन्ते तत्सम्बद्धविभक्तिषु एव अत्र उदाहरणानि अस्माभिः ज्ञातव्यानि। अन्यथा द्वितीयादिविभक्तिः विहाय अन्याः यदि विभक्तयः वर्तन्ते तत्र आम्भावः न भवति इति कथयति। अत्र केचिदिति नाम केचन अत्र इत्थं कथयन्ति। मूले पश्यन्तु। अत्र केचित् आमादेशः द्वितीयायाः एव, द्वितीयादि अपि न, द्वितीयायाः एव भाष्यादौ तथैवोदाहृतत्वात्। नाम भाष्यादिषु ग्रन्थेषु तथैव उदाहृतं वर्तते इति कारणात्। एवं खलु। तेन मूले उक्तं, तेनेति मूले पश्यन्तु। तेन स्त्री नपुंसकयोः अपि तृतीयादिषु पुंवदेव रूपम् इत्याहुः। तर्हि स्त्रीलिङ्गे नपुंसकलिङ्गे वा तृतीयादिषु नाम तृतीयाविभक्तितः आरभ्य पुंवदेव रूपं नाम पुंसि यथा रूपाणि भवन्ति तद्वदेव रूपं भवति इति आहुः इति कथयन्ति केचन इति भावः। एवं किल। कथयति व्याख्याता अत्र कथयति द्वितीया इतरविभक्तिषु नाम द्वितीयातः भिन्नविभक्तयः याः वर्तन्ते नाम तृतीयादयः आम्भावविरहेण इत्यर्थः। नाम तत्र आम्भावो न भवति इति। पुंवदेव नाम पुंवदेव रूपाणि भवन्ति नाम आम्भावविरहे सति बहुलग्रहणात् पुंवत्वे टाबभावे प्रथमद्वितीयादिविभक्तिषु प्रथमतृतीयादिविभक्तिषु नाम प्रथमाविभक्तिः तृतीयादयः च विभक्तयः याः वर्तन्ते पुंवदेव रूपं नाम पुंसि यथा रूपाणि भवन्ति तद्वदेव तत्रापि रूपं भवति इति। अन्योन्यम् इत्येव, अन्योन्याम् इत्यादिकं न इति भावः इति केचिदिति केचन कथयन्ति। कथयति अग्रे नपुंसकत्वे प्रथमतृतीयादिविभक्तिषु आम्भावविरहात् नाम आम्भावो न भवति इति कारणात् प्रथमा एकवचनस्य इदं पुंवदेव रूपम् इत्यर्थः खलु। मूले उक्तं खलु तेन स्त्रीनपुंसकयोः अपि तृतीयादिषु पुंवदेव रूपम् इत्याहुः नाम पुंवदेव रूपं भवति इति भावः। इदं पुंवदेव रूपम् अर्थात् अन्योन्यम् इति यद् व्यवह्रियते खलु तद्वदेव रूपम् अन्योन्यं परस्परम् इतरेतरं। तत्र आमादेशभावप्रसङ्गः एव नास्ति। कुतः भाष्ये तथा उदाहृतत्वात्, भाष्ये तथा उदाहरणं दृश्यते अतः कारणात्। सिद्धान्तमाह नाम इति केचित् कथयन्ति परन्तु वस्तुतः एवं नास्ति। वस्तुतः यदस्ति तत् श्रूयतां। कथयति सिद्धान्तमाह अन्ये द्विती
मूले पश्यन्तु। अन्ये तु उदाहरणस्य दिङ्मात्रत्वात् सर्वविभक्तीनाम् आदेशमाहुः इति। अन्ये जनाः दिङ्मात्रत्वात् नाम दिक्प्रदर्शनमात्रत्वात् इत्यर्थः। उपलक्षणत्वादिति यावत्, अर्थात् भाष्ये भोः द्वितीयायाः एव उदाहरणं दत्तं, तत् सा तु काचित् दिक् दर्शिता वर्तते। नाम एवं यथा इदम् उदाहरणं वर्तते तद्वत् अन्यानि अपि उदाहरणानि सम्भवन्ति इति। सा तु ग्रन्थकर्तॄणां शैली भवति। यदि नूनमेव द्वितीयातः इतरविभक्तिषु तासाम् इतरविभक्तीनां पुंवदेवरूपाणि विवक्षितानि अभविष्यन्, अथवा तत्र आम् भावः यः वर्तते तस्य विकल्पः नेष्टः अभविष्यत्, तर्हि निश्चयेन भाष्यकारः तत्रापि प्रकाशं करोति स्म। परन्तु तथा न उक्तं, तथा सः न कृतवान्। अतः तेन यदुदाहरणं प्रदत्तं तदुदाहरणं पुरस्कृत्य अस्माभिः तत्र तस्य उदाहरणस्य अन्योदाहरणानां सत्त्वे उपलक्षणत्वं ग्राह्यम्। तद्वत् अन्यासु विभक्तिषु अपि उदाहरणं सम्भवति। एतादृश उपलक्षणत्वं तत्र भाष्ये प्रदत्तानाम् उदाहरणानाम् अस्माभिः ग्राह्यम्। एवं खलु। नाम भाष्ये तथा उदाहरणानि दृष्ट्वा ज्ञायते यत् एतादृशानि उदाहरणानि अन्यापि सम्भवन्ति, इदमेव उपलक्षणत्वम्। अस्तु, अग्रे कथयति। अथ अत्र बहुलग्रहणानुवृत्तेः प्रयोजनकथनप्राचीनश्लोकमाह इति। बहुलग्रहणं कुत्र अनुवर्तते? असमासवद्भावे नैव अत्र स्त्री पुंनपुंसकयोरुत्तरपदस्थाया विभक्तेः आम् भावो वा वक्तव्यः इति वार्तिके। एतस्मात् वार्तिकात् प्राक्तनवार्तिके कृतस्य बहुलग्रहणस्य अनुवर्तनं भवति। न ततोपि प्राक्तनवार्तिके एवं खलु। किं तद्? कर्मव्यतिहारे सर्वनाम्नो द्वे वाच्ये समासवच्च बहुलं। तस्मात् वार्तिकात् असमासवद्भावे पूर्वपदस्य सुपः सूर्वक्तव्यः इत्यत्र इतश्च तत्पदं स्त्रीनपुंसकयोरुत्तरपदस्थाया विभक्तिरां भावो वा वक्तव्यः इत्यत्र च बहुलग्रहणं तद् प्राप्तं भवति। आम्, द्वितीये वाक्ये तस्य फलम् अस्ति वा न वा इति तु मूले उदाहरणानि दृष्ट्वा ज्ञातुं शक्यन्ते। परन्तु तृतीये वार्तिके तु तस्य सम्बन्धः वर्तते। अपि च तेन विशिष्टार्थसिद्धिरपि तत्र क्रियते। केन? बहुलग्रहणेन। एवं किल? तर्हि अग्रे उच्यते, तदेव पश्यन्तु। कथं पङ्क्तिः आरब्धः आसीत्? अथात्र बहुलग्रहणानुवृत्तेः प्रयोजनकथनपरप्राचीनश्लोकमाह। प्राचीनश्लोकः कश्चन वर्तते। बहुलग्रहणस्य प्रयोजनं किं? नाम तस्य प्रकृते अनुवृत्तेः प्रयोजनं किम् इति कथयति। दलद्वय इति मूले पश्यन्तु। दलद्वयेटावभावः क्लीबे चादृविरहस्वमोः
दलद्वये टाबभावः क्लीबे चाद्विरहः स्वमोः अनुष्टुप् छन्दसि वर्तते। अग्रे कथयति समासे सोर्लुक्चेति सिद्धं बाहुलकात्रयम्। एवं खलु दलद्वयेन यत्र द्वित्वं कृत्वा दलद्वयं भागद्वयं यल्लब्धं वर्तते कस्यचित् पदस्य टाबभावः नाम टापः अभावः तद् अन्योन्याम् इत्यादिषु अस्माभिः दृष्टमेव। क्लीबे चादृढविरहः स्वमोः नपुंसकलिङ्गे च अद्लभावः न भवति कस्य स्थाने सु अपि च अम् इत्यस्य स्थाने। समासे सोर्लुक् चेति समासे तत्र सोः लुक् भवति। सिद्धं बाहुलकात्रयं नाम एतत् कार्यत्रयं बाहुलकात् नाम विगतवार्तिकात् बहुलग्रहणसामर्थ्यात् प्रकृते सिद्धं भवति इति भावः। समीचीनं। क्रमशः तत्र कथयति अग्रे विवरणं मूलम् आदाय व्याख्याता नाम अस्य वार्तिकस्य विवरणम् अथवा अर्थकथनम् अथवा उदाहरणपूर्वकम् अस्य अर्थस्मारणं कथयति। दलद्वय इति कथयति स्त्रीलिङ्गेषु अन्यपरतरशब्देषु क्षन्तव्यः स्त्रीलिङ्गेषु अन्यपर इतरशब्देषु एवं स्त्रीलिङ्गेषु स्त्रीलिङ्गं येषां ते स्त्रीलिङ्गाः तेषु स्त्रीलिङ्गेषु केषु ते के अन्यपरेतरशब्दाः नाम अन्यशब्दः परशब्दः इतरशब्दश्च अन्यपरेतरशब्देषु कर्मव्यतिहारे द्वित्वे सति कर्मव्यतिहारत्वं तत्र गम्यते अतः द्वित्वे सति नाम द्वित्वं भवति इति कृत्वा पूर्वोत्तरखण्डयोः एवं खलु पुंवत्वात् टावनिवृत्तिरित्यर्थः। तर्हि तद् पुंवद्भावः अपि एतेनैव भवति वा यत् पुनः पुनः उच्यमानः आसीत् व्याख्यात्रा पूर्वं खलु। दलद्वये टावभावः नाम स च टावभावः पुंवत्वे सत्येव निवृत्तिम् अर्हति न तद्विनापि अर्हति क्लेशो नास्ति परन्तु तत्र एतादृशः अर्थः एतेन व्याख्यात्रा स्वीक्रियमाणः वर्तते इति स्मरन्तु। कारिकायां तु साक्षात् पुंवद्भावः इति नोक्तं दलद्वये टाबभावः इत्येव उक्तं। टाबभावाय यदि बहुलग्रहणसामर्थ्यात् टाबभावः एव कर्तव्यः तर्हि पुंवद्भावं विधाय एव टाबभावः वक्तव्यः इति अपेक्षितमस्ति वा न खलु। विधानसामर्थ्यात् साक्षादपि टाबभावः वक्तुं शक्यः खलु। अस्तु तथापि व्याख्यातुः मतानुसारं या व्याख्या अस्ति तां पश्यन्तः गच्छामः। कथयति पूर्वोत्तरखण्डयोः पुंवत्वात् टावनिवृत्तिरित्यर्थः पुंवत्वात् तत्र टापः निवृत्तिः भवति इति अर्थः तत्र ग्राह्यः। अग्रे कथयति यद्यपि इतरेतरम् इत्यत्र समासवत्वात् समासः भवति सर्वनामनवृत्तिमात्रे पुंवद्भावः इति पुंवत्वादेव पूर्वखण्डे टापभावः सिद्धः। पूर्वखण्डस्य तु टापभावः भवति पूर्वस्येव इदम् इति उक्तं खलु। तथापि उत्तरखण्डे एवं किल टापभावार्थं नाम उत्तरखण्डे तत्र टापः अभावार्थं बाहुलकाश्रयणम् इति भावः नाम टापः अभावः भवतु एतदर्थं तत्र बाहुलकाश्रयणम् अत्र कृतं नाम उत्तरपदं यद् वर्तते तस्यापि टापः निवृत्तिः स्यात् निवृत्तिः भवतु इत्येतदर्थं तत्र बाहुलकत्वस्य आश्रयणं कृतं वर्तते इति भावः। समीचीनं। ततः अग्रे कथयति नाम इति प्राचीनानां या एषा कारिका वर्तते सा प्रमाणत्वेन स्वीकृता वर्तते अत्र इति अवधानं भवतु। तत्र च दलद्वये टाबभावः इत्यस्य
प्रयोजनमुक्तं नाम व्याख्यातं। तच्च अन्योन्याम् इत्यादिषु अस्माभिः दृष्टमेव। अग्रे कथयति क्लीब इति मूले पश्यन्तु। क्लीबे चादृढविरहः स्वमोहो। अनयोरपि विषये अस्माभिः पठितम् अस्ति, परन्तु क्रमशः कथयन् अस्ति। कथयति अन्योन्यम् इत्यादौ अदृढादेशविरहः इत्यर्थः। नाम अदृढादेशः न प्रवर्तते सति निमित्ते सत्यपि न निमित्ते सत्यपि न प्रवर्तते इति भावः। एवं खलु। अग्रे उच्यते समासे सोरिति। चतुर्थं नैव तृतीयं पादं पश्यन्तु। कारिकायाः समासे सोरलुक् चेति। नाम समासे सोः अलुक्। एवं खलु। कथयति कृतद्वित्वस्य अन्येन समासे। नाम द्वित्वं यत्र कृतं भवति तस्य अन्येन सह केनचन समासः यदि भवति पूर्वखण्डस्य इत्यर्थः। नाम पूर्वखण्डस्य अलुक् तत्र भवति। समासे सोरलुक् चेति सिद्धं। पूर्वखण्डस्य अलुक् भवति इति। एवं खलु। इदं कृतद्वित्वस्य अन्येन समासः तादृशम् उदाहरणम् एतावता न दृष्टम् अस्माभिः। तदुदाहरणम् अग्रे प्रदास्यते, तत्रापि चर्चा करिष्यते। अचिरेण तानि उदाहरणानि अपि चर्चयिष्यन्ते। तथा हीति। एवं खलु। मूले पश्यन्तु। तथा हि अन्योन्यं परस्परम् इत्यत्र दलद्वयेऽपि टाप् प्राप्तः। कथयति यथा इदं स्पष्टं भवति तथा उदाहृत्य प्रदर्श्यते इत्यर्थः। नाम तथा हीति। तथा हि इत्यस्य अर्थः नाम वार्तिकेन नैव कारिकया यदुक्तं, कारिकायां बहुलग्रहणसामर्थ्यात् यद्यद् लभ्यते इति यदुक्तं, वार्तिककारेण यद् बहुलग्रहणं कृतं तेन बहुलग्रहणेन किं किं लभ्यते इति यदुक्तं तद् उदाहृत्य प्रदर्श्यते। अन्योन्यं परस्परम् इत्यत्र दलद्वयेऽपि टाप् प्राप्तः। कथयति यथेदं स्पष्टं भवति तथा उदाहृत्य प्रदर्श्यते इति। परस्परम् इत्यत्र अन्योन्यं परस्परम् इत्यत्र दलद्वयेऽपि टाप् प्राप्तः। नाम स्त्रीलिङ्गे अन्योन्यम् इत्यपि रूपं साधितं खलु, परस्परम् इत्यपि रूपं साधितं खलु। अन्याम् अपि च पराम् एवं खलु। तत्र टाप् तु आसीदेव। टाप् प्राप्तः नाम टाप् तथैव तत्र स्थितः स्यात् इति प्राप्तिः भवति, परन्तु टापभावः उच्यते बहुलग्रहणसामर्थ्यात् इति कारिकया ज्ञाप्यते। अग्रे कथयति ननु पूर्वदले सर्वनाम्नः वृत्तिमात्रे इति पुंवत्वेन एव टाप् निवृत्तेः तदेव एतद्विषयिणी जिज्ञासा मध्येपि अस्माकम् उत्पन्ना आसीत्। तस्याः अपि इदानीं समाधानं भविष्यति। नाम क्व अन्योन्यं परस्परम् इत्यादिकं यत् साधितम् अस्माभिः स्त्रियामपि। एवं खलु। कथयति पूर्वदले सर्वनाम्नः वृत्तिमात्रे इति पुंवत्वेन एव टाप् निवृत्तेः सिद्धत्वात्। नाम टापः निवृत्तिः सिद्धा भवति इति कारणात् तद्विषये बहुलग्रहणं नादर्तव्यम् इत्याशङ्क्य निराकरोति। नाम अतः पुंवद्वार्थम् अत्र बहुलग्रहणं न कर्तव्यं, तस्य बहुलग्रहणं नादर्तव्यम् इति आशङ्क्यते, परन्तु तथा नास्ति। न चेति इत्यादिना तत्र निराक्रियते। कथं निराकृत्य पुंवद्भावस्य चारितार्थ्यम् अत्र उच्यते तद्वयम् अग्रिमे पाठे श्रोष्यामः। अद्यतनपाठे तावत् एतावानेव भागः अत्र पठ्यते। मङ्गलं कुर्मः। अत्रैव उपसंहरामः अद्यतनं पाठं। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च।
वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च वैयाकरणसिद्धान्तकौमुद्याः द्विरुक्तप्रकरणस्यास्य अस्माकं क्रमे षष्ठः एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।